ध्यानम्। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं साईनाथं त्रिगुणरहितं सद्गुरुं तं नमामि। स्तोत्रम्। अखण्ड सच्चिदानन्दश्चाखिलजीववत्सलः अखिलवस्तुविस्तारश्चात्पराज्ञाभिवन्दितः अखिलचेतनाविष्टश्चाखिलवेदसम्प्रदः अखिलाण्डेशरूपोऽपि पिण्डे पिण्डे प्रतिष्ठितः अग्रणीरज्ञभ्रूमा चागणितगुणस्तथा अघौघसन्निवर्ते चाचिन्त्यमहिमाचलः अच्युतश्च तथा च अजातशत्रुरेव च अज्ञानतिमिरान्धानां चक्षुरुन्मीलनक्षमः आजन्मस्थितिनाशश्च अणिमादिविभूषितः अत्युन्नतध्वनिज्वालामाज्ञयौवनिवर्तकः अत्युल्बणमहासर्पादपि भक्तसुरक्षिता अतितीव्रतपस्तप्तश्चातिनम्रस्वभावकः अन्नदानसदानिष्ठ अतिथिः भुक्तशेषभुक् अदृश्य लोकसञ्चारी अदृष्टपूर्वदर्शिता अद्वैतवस्तुतत्त्वज्ञ अद्वैतानन्दवर्षकः अद्भुतानन्तशक्तिश्च अधिष्ठानो यथोक्षजः अधर्मतरुच्छेता च अधियज्ञः स एव च अधिभूतोऽधिदैवश्च तथाध्यक्ष इतीरितः अनघोऽनन्तनामा च अनन्तगुणभूषणः अनन्तमूर्त्यनन्तश्च अनन्तशक्तिसंयुतः अनन्ताश्चर्यवीर्यश्चानह्लक अतिमानितः अनवरतसमाधिस्थः अनाथपरिरक्षकः अनन्यप्रेमसंहृष्टगुरुपादविलीनः अनाधृताष्टसिद्धिश्च अनामयपदप्रदः अनादिमत्परब्रह्मा अनाहतदिवाकरः अनिर्देश्यवपुश्चैष अनिमेषेक्षितप्रजः अनुग्रहार्थमूर्तिश्च अनुवर्तितवेङ्कोशः अनेकदिव्यमूर्तिश्च अनेकाद्भुतदर्शनः अनेकजन्मजं पापं स्मृतिमात्रेण हारकः अनेकजन्मवृत्तान्तं सविस्तारमुदीरयन् अनेकजन्मसम्प्राप्तः कर्मबन्धविदारणः अनेकजन्मसंसिद्धः शक्तिज्ञानस्वरूपवान् अन्तर्बहिश्च सर्वत्र व्याप्ताखिलचराचरः अन्तर्हृदयाकाश अन्तकालेऽपि रक्षकः अन्तर्याम्यन्तरात्मा हि अन्नवस्त्रेप्सितप्रदः अपराजितशक्तिश्च अपरिग्रहभूषितः अपवर्गप्रदाता च अपवर्गमयो हि सः अपान्तरात्मरूपेण सृष्टुरिष्टप्रवर्तकः अपावृतकृपागारो अपारज्ञानशक्तिमान् तथा पार्थिवदेहस्थ अपां पुष्पनिबोधकः अप्रपञ्चो प्रमत्तश्च अप्रमेयगुणाकारः अप्राकृतवपुश्चैव अप्राकृतपराक्रमः अप्रार्थितेष्टदाता वै अब्दुल्लादिपरागतिः अभयं सर्वभूतेभ्यो ददामीति व्रती च सः अभिमानादिदूरश्च अभिषेक च मत्कृतिः अभीष्टवरवर्षे च अभीक्ष्णदिव्यशक्तिभृत् अभेदानन्दसन्धाता अमत्योऽमृतवाक्श्रुतिः अरविन्ददलाक्षश्च तथामितपराक्रमः अरिषड्वर्गनाशी च अरिष्टज्ञोर्हसत्तमः अलभ्यलाभसन्धाता अल्पदानसुतोषितः अल्ला नाम सदा वक्ता अलं बुद्ध्या स्वलङ्कृतः अवतारित सर्वेशो अवधीरितवैभवः अवलम्ब्य स्वपदाब्जः अवलीयेति विश्रुतः अवधूताखिलोपाधि अविशिष्टः स एव हि अवशिष्टस्वकार्यार्थे त्यक्तदेहं प्रविष्टवान् अवाक्पाणिपादोरु अवाङ्मानसगोचरः अवाप्त सर्वकामोऽपि कर्मण्येव प्रतिष्ठितः अविच्छिन्नाग्निहोत्रश्च अविच्छिन्नसुखप्रदः अवेक्षितदिगन्तस्थप्रजापालननिष्ठितः अव्याजकरुणासिन्धुरव्याहतेष्टिदेशगः अव्याकृतोपदेशश्च अव्याहतसुखप्रदः। अशक्यशक्यकर्ता च अशुभाशयशुद्धिकृत्। अशेषभूतहृत्साणु अशोकमोहशृङ्खलः। अष्टैश्वर्ययुतत्यागी अष्टसिद्धिपराङ्मुखः। असंयोगयुक्तात्मा असङ्गदृढशस्त्रभृत्। असङ्ख्येयावतारेषु ऋणानुबन्धिरक्षितः। अहं ब्रह्मस्थितप्रज्ञ अहं भावविवर्जितः। अहं त्वं च त्वमेवाहमिति तत्त्वप्रबोधकः। अहेतुककृपासिन्धुरहिंसा निरतस्तथा। अक्षीणसौहृदोक्षय तथाक्षयसुखप्रदः। अक्षरादपि कूटस्थादुत्तमपुरुषोत्तमः। आखुवाहनमूर्तिश्च आगमाद्यन्तसन्नुतः। आगमातीतसद्भाव आचार्यपरमस्तथा। आत्मानुभवसन्तुष्टो आत्मविद्याविशारदः। आत्मानन्दप्रकाशश्च आत्मैव परमात्मधृक्। आत्मैकसर्वभूतात्मा आत्मा रामः स आत्मवान्। आदित्यमध्यवर्ती च आदिमध्यान्तवर्जितः। आनन्दपरमानन्द तथानन्दप्रदो हि सः। आनाकमातृताज्ञश्च आनतावननिवृत्तिः। आपदामपहर्ता च आपद्बान्धव एव हि। आफ्रिकागतवैद्याय परमानन्ददायकः। आयुरारोग्यदाता च आत्तत्राणपरायणः। आरोपणापवादैश्च मायायोगवियोगकृत्। आविष्कृततिरोधत्त बहुरूपविडम्बनः। आर्द्रचित्तेन भक्तानां सदानुग्रहवर्षकः। आशापाशविमुक्तश्च आशापाशविमोचकः। इच्छादीनजगत्सर्व इच्छादीनवपुस्तथा। इष्टेप्सितार्थदाता च इच्छामोहनिवर्तकः। इच्छोक्तदुःखसंचेता इन्द्रियारातितत्पः। इन्दिरारमणाह्लादी नाम साहस्रपोतहृत्। इन्देवरदळज्योतिर्लोचनालङ्कृताननः। इन्दुशीतालभाषी च इन्दुवत्प्रियदर्शनः। इष्टापूर्तसतैर्लब्धः इष्टदैवस्वरूपधृत्। इष्टिकादानसुप्रीतः इष्टिकालयरक्षितः। ईशाशक्तमनोबुद्धिः ईशाराधनतत्परः। ईशिताखिलदेवश्च ईशावास्यार्थसूचकः। उच्चारणाकृते भक्तहृदान्त उपदेशकः। उत्तमोत्तममार्गे च उत्तमोत्तारकर्मकृत्। उदासीनवदासीन उद्धरामीत्युदीरकः। उद्धवाय मया प्रोक्तं भागवतमिति ब्रुवन्। उन्मत्तस्वाभिगोप्ता च उन्मत्तवेशनामधृत्। उपद्रवनवारी च उपांशुजपबोधकः। उमेशामेशयुक्तात्मा ऊचितभक्तिलक्षणः। ऊचितवाक्प्रदाता च ऊध्वरेतस्तथैव च। ऊर्ध्वमूलमधः भस्मसात्करः। ऊर्ध्वगतिविधाता च ऊर्ध्वबद्धद्विकेतनः। ऋजुऋतुम्बरप्रज्ञ ऋणक्लिष्टधनप्रदः। ऋणानुबद्धजन्तूनां ऋणमुख्यै फलप्रदः। एकाकी चैकभक्तिश्च एकवाक्कायमानसः। एकादश्यां स्वभक्तानां स्वतनोकृतिनिष्कृतिः। एकाक्षरपरज्ञानी एकात्मा सर्वदेशतृक्। एकस्वरप्रतीतिश्च एकरीत्या धृताखिलः। ऐक्यानन्दगतद्वन्द्वा ऐक्यानन्दविधायकः। ऐक्यकृदैक्यभूतात्मा ऐहिकामुष्किकप्रदः। ओङ्कारादर ओजस्वी औषधीकृतभस्मदः। कथाकीर्तनपद्धत्यां नारदानुष्ठितं स्तुवन्। कपर्दे क्लेशनाशी च कबीरदासावतारकः। कपर्दे पुत्ररक्षार्थमनुभूत तदामयः। कमलास्विष्टपादाब्ज कमलायतलोचनः। कन्दर्पदर्पविध्वंसी कमनीयगुणालयः। कर्ता कर्तान्यथा कर्ता कर्मयुक्तोऽप्यकर्मकृत्। कर्मकृत्कर्म निर्मुक्तः कर्मा कर्म विचक्षणः। कर्मबीजक्षयं कर्ता कर्मनिर्मूलनक्षमः। कर्मव्याधिव्यपोही च कर्मबन्धविनाशकः। कलिमलापहारी च कलौ प्रत्यक्षदैवतं। कलियुगावतारश्च कल्युद्धभवभञ्जनः। कल्याणानन्तनामा च कल्याणगुणभूषणः। कविदासगणुत्राता कष्टनाशकरौषधम्। काकादीक्षितरक्षायां धुरीणोऽहमितीरकः। कानाभिलादपि त्राता कान। प्रदाता च कामादिशत्रुनाशनः। काम्यकर्मसु नन्यस्तः कामेरासक्तिनाशकः। कालश्च कालकालश्च कालातीतश्च कालकृत्। कालदर्पविनाशे च कालरातश्च न क्षमः। कालशुनकदत्तान्नं ज्वरं हरेदिति ब्रुवन्। कालाग्निशत्रुसक्रोधः काशीरामसुरक्षकः। कीर्तिव्याप्तदिगन्तश्च कुप्नीवीतकलेबरः। कुम्भाराग्निशिशुत्राता कुष्ठरोगनिवारकः। कूटस्थश्च कृतज्ञश्च कृत्स्नक्षेत्रप्रकाशकः। कृत्स्नज्ञश्च कृपापूर्णः कृपया पालितार्भकः। कृष्णरामशिवात्रेयमारुत्यादिस्वरूपधृत्। केवलात्मानुभूतिश्च कैवल्यपददायकः। कोविदः कोमलाङ्गश्च कोपव्याजशुभप्रदः। कोऽहमिति दिवानक्तं विचारमनुशासकः। क्लिष्टरक्षाधुरीणश्च क्रोधचित्क्लेशनाशनः। गगनः सूक्ष्मविस्तारः गम्भीरमधुरस्वनः। गङ्गातीरनिवासी च गङ्गोत्पत्तिपदाम्बुजः। गङ्गागिरिरिति ख्यातयतिश्रेष्ठेन संस्तुतः। गन्धपुष्पाक्षतैः पूज्य गतिविद्गतसूचकः। गह्वरेष्ठपुराणश्च गर्वमात्सर्यवञ्चितः। गाननृत्यविनोदश्च गालवङ्कर्वरप्रदः। गिरीशशत्रुसत्यागी गीताचार्यः स एव च। गीताद्भुतार्थवक्ता च गीतारहस्यसम्प्रदः। गीताज्ञानमयश्चासौ गीतापूर्णोपदेशकः। गुणातीतो गुणात्मा च गुणदोषविवर्जितः। गुणागुणेषु वर्तन्त इत्यनासक्तिसुस्थिरः। गुप्तो गुहाहितो गूढो गुप्तसर्वनिबोधकः। गुर्वं हृतीव्रभक्तिश्चेत्तदेवालमितीरयन्। गुरुर्गुरुतमो गुह्यो गुरुपादपरायणः। गुर्वेशाङ्घ्रि सदाध्याता गुरुसन्तोषवर्धनः। गुरुप्रेमसमालब्धपरिपूर्णस्वरूपवान्। गुरुपासनसंसिद्धः गुरुमार्गप्रवर्तकः। गुर्वात्मदेवता बुद्ध्या ब्रह्मानन्दमयस्तथा। गुरुः समाधिपार्श्वस्थनिम्बच्छायानिवासकृत्। गुरुवेङ्कुशसम्प्राप्तवस्त्रेष्टिका सदा धृतः। गुरुपरम्परादिष्टसर्वत्यागपरायणः। गुरुपरम्पराप्राप्तसच्चिदानन्दमूर्तिमान्। गृहहीनमहाराजो गृहमेधिपराश्रयः। गोपीं स्त्राता यथा कृष्णस्तथा नाच्ने कुलावनः। गोपालगण्डूरायादिपुत्रपौत्रादिवर्धनः। गोष्पदीकृतकष्टाब्धिर्गोदावरीतटागतः। चतुर्भुजश्चतुर्बाहुनिवारितनुसङ्कटः। चमत्कारैः सङ्क्लिष्टोद्भक्तिज्ञानविवर्धनः। चन्दनालेपरुष्टानां दुष्टानां धर्षणक्षमः। चन्दोत्करादिभक्तानां सदा पालननिष्ठितः। चराचरपरिव्याप्तश्चर्मदाहेऽप्यविक्रियः। चन्भायाख्यपटेलार्थं चमत्कारसहायकृत्। चिन्तामज्ञपरित्राणे तस्य सर्वभारं वहः। चित्रातिचित्रचारित्रश्चिन्मयानन्द एव हि। चिरवासकृतैर्बन्धैः शिर्डीग्रामं पुनर्गतः। चोराद्याहृतवस्तूनि दत्तान्येवेति हर्षितः। छिन्नसंशय एवासौ छिन्नसंसारबन्धनः। जगत्पिता जगन्माता जगत्त्राता जगद्धितः। जगत्स्रष्टा जगत्साक्षी जगद्व्यापी जगद्गुरुः। जगत्प्रभुर्जगन्नाथो जगदेकदिवाकरः। जगन्मोहचमत्कारः जगन्नाटकसूत्रधृक्। जगन्मङ्गलकर्ता च जगन्मायेति बोधकः। जडोन्मत्तपिशाचाभोऽप्यन्तः सच्चित्सुखस्थितः। जन्मबन्धविनिर्मुक्तः जन्मसाफल्यमन्त्रदः। जन्म जन्मान्तरज्ञश्च जन्मनाशरहस्यवित्। जनजल्पमनाद्यत्य जपसिद्धिमहाद्युतिः। जप्तनामसु सन्तुष्टहरिप्रत्यक्षभावितः। जपप्रेरितभक्तश्च जप्यनामाजनेश्वरः। जलहीनस्थले भिन्नभक्तार्थं जलसृष्टिकृत्। जवारालीति मौलाना सेवने क्लिष्टमानसः। जातग्रामात् गुरुर्ग्रामं तस्मात् पूर्वस्थलं व्रजन्। जातिर्भेदमतैर्भेद इति भेदतिरस्कृतः। जातिविद्याधनैश्चापि हीनानाथहुदावनः। जाम्बूनदपरित्यागी जागरूकावितप्रजः। जायापत्यगृहक्षेत्रस्वजनस्वार्थवज्जितः। जितद्वैतमहामोहो जितक्रोधो जितेन्द्रियः। जेति गन्धर्पदर्पश्च जितात्मा जितषड्रिपुः। जीर्णहूणालयस्थाने पूर्वजन्मकृतं स्मरन्। जीर्णहूणालयं चाद्य सर्वमत्यालयं करः। जीर्णवस्त्रसमं मत्वा देहं त्यक्त्वा सुखं स्थितः। जीर्णवस्त्रसमं पश्यन् त्यक्त्वा देहं प्रतिष्ठवान्। जीवन्मुक्तश्च जीवानां मुक्तिसद्गतिदायकः। ज्योतिःशास्त्ररहस्यज्ञ ज्योतिज्ञानप्रदस्तथा। ज्योक्ष्यसूर्यं दृशा पश्यन् ज्ञानभास्करमूर्तिमान्। ज्ञातसर्वरहस्यश्च ज्ञातब्रह्मपरात्परः। ज्ञानभक्तिप्रदश्चासौ ज्ञानविज्ञाननिश्चयः। ज्ञानशक्तिसमारूढ ज्ञानयोगव्यवस्थितः। ज्ञानाग्निदग्धकर्मा च ज्ञाननिर्धूतकल्मषः। ज्ञानवैराग्यसन्धाता ज्ञानसञ्छिन्नसंशयः। ज्ञानापास्तमहामोह ज्ञानीत्यात्मैव निश्चयः। ज्ञानेश्वरी पठद्दैव प्रतिबन्धनिवारकः। ज्ञानं ज्ञेयं ज्ञानगम्यं ज्ञातसर्वपरं मतः। ज्योतिषां प्रथमज्योतिर्ज्योतिर्हीनद्युतिप्रदः। तपःसन्दीप्ततेजस्वी तप्तकाञ्चनसन्निभः। तत्त्वज्ञानार्थदर्शी च तत्त्वमस्यादिलक्षितः। तत्त्ववित्तत्त्वमूर्तिश्च तन्द्रालस्य विवज्जितः। तत्त्वमालाधरश्चैव तत्त्वसारविशारदः। तच्चितान्तकदूतश्च तमसः परः उच्यते। तात्या गणपतिप्रेष्ठस्तात्यानूर्गर्गतिप्रदः। तारकब्रह्मनामा च तमोरजो विवज्जितः। तामरसदलाक्षश्च ताराबायासुरक्षः। तिलकपूजिताङ्घ्रिश्च तिर्यग्जन्तुगतिप्रदः। तीर्थकृतनिवासश्च तीर्थपादैतीरितः। तीव्रभक्तिनृसिंहादिभक्तालीभूर्यनुग्रहः। तीव्रप्रेमविरागाप्तवेङ्कटेशकृपानिधिः। तुल्यप्रिया प्रियश्चैव तुल्यनिन्दात्मसंस्तुतिः। तुल्याधिकविहीनश्च तुष्टसज्जनसंवृतः। तृप्तात्मा च तृषाहीनस्तृणीकृतजगद्वसुः। तैलीकृतजलापूर्णदीपसञ्ज्वलितालयः। त्रिकालज्ञस्त्रिमूर्तिश्च त्रिगुणातीत उच्यते। त्रियामायोगनिष्ठात्मा दशदिग्भक्तपालकः। त्रिवर्गमोक्षसन्धाता त्रिपुटीरहितस्थितिः। त्रिलोकस्वेच्छसञ्चारी त्रैलोक्यतिमिरापहः। त्यक्तकर्मफलासङ्गस्त्यक्तभोग सदा सुखी। त्यक्तदेहात्मबुद्धिश्च त्यक्तसर्वपरिग्रहः। तक्त्वा मायामयं सर्वं स्वेमहिम्नि सदा स्थितः। दण्डधृद्दण्डनार्हाणां दुष्टवृत्तेर्निवर्तकः। दम्भदर्पादिदूरश्च दक्षिणामूर्तिरेव च। दक्षिणादानकर्तृभ्यो दशधा प्रतिदायकः। दक्षिणाप्रार्थनाद्वारा शुभकृत्तत्त्वबोधकः। दयापरो दया सिन्धुर्दत्तात्रेयः स एव हि। दरिद्रोऽयं धनी वेति भेदाचारविवज्जितः। दहराकारभानुश्च दग्धहस्तार्भकावनः। दारिद्र्यदुःखभीतिज्ञो दामोदरवरप्रदः। दानसौण्डस्तथा दान्तदानैश्चान्यान् वशं नयन्। दानमार्गस्खलत्पादा नानाचान्दुर्गरावणः। दिव्यज्ञानप्रदश्चासौ दिव्यमङ्गलविग्रहः। दीनदयापरश्चासौ दीर्घधृक्तीनवत्सलः। दुष्टानां दमने शक्तः दुराधर्षतपोबलः। दुर्भिक्षोऽप्यन्नदाता च दुरादृष्टविनाशकृत्। दुःखशोकभयद्वेषमोहाद्यः शुभनाशकः। दुष्टनिग्रहशिष्टानुग्रहरूपमहाव्रतः। दुष्टमूर्खजडादीनामप्रकाशस्वरूपवते। दुष्टजन्तुपरित्राता दूरवर्ति समस्तदृक्। दृश्यं नश्यं न विश्वास्यमिति बुद्धिप्रबोधकः। दृश्यं सर्वं हि चैतन्यमित्यानन्दप्रतिष्ठः। देहे विगलितासश्च देहायात्रार्थमन्नभुक्। देहो गेहस्ततो मान्तु निन्ये गुरुरितीरकः। देहात्मबुद्धिहीनश्च देहमोहप्रभञ्जनः। देहो देवालयस्तस्मिन् देवं पश्येत्युदीरयन्। दैवी सम्पत्प्रपूर्णश्च देशोद्धारसहायकृत्। द्वन्द्वमोहविनिर्मुक्तद्वन्द्वातीतविमत्सरः। द्वारकामायिवासी च देशद्रोहि विवज्जितः। द्वैताद्वैतविशिष्टादीन् काले स्थाने विबोधकः। धनहीनान् धनाढ्यं च समदृष्टैन रक्षकः। धनदेन समत्यागी धरणीधरसन्निभः। धर्मज्ञो धर्मसेतुश्च धर्मस्थापनसम्भवः। धूमाले उपासनी पत्न्यो निर्वाणे सद्गतिप्रदः। धूपखेडा पटेल चान्भाय नष्टास्वस्थानसूचकः। धूमयानात् पतत्पाथे वारपत्नी सुरक्षकः। ध्यानावस्थितचेताश्च धृत्युत्साहसमन्वितः। नतजनावनश्चासौ नरलोकमनोरमः। नष्टदृष्टिप्रदाता च नरलोकविडम्बनः। नागसर्पे मयूरे च समारूढशनाननः। नानाचान्दोर्कमाहूया तत्सत्कत्यै कृतोद्यमः। नानानिम्मोन्नरस्यान्ते स्वाङ्घ्री ध्यानलयप्रदः। नानादेशाभिधाकारो नानाविधिसमर्चितः। नारायण महाराज संश्लाघितपदाम्बुजः। नारायणपरश्चैव तथासौ नामवज्जितः। निगृहीतेन्द्रियग्रामः निगमागमगोचरः। नित्यसर्वगतस्थाणुर्नित्यतृप्तो निराश्रयः। नित्यान्नदानधर्मिष्ठो नित्यानन्दप्रवाहकः। नित्यमङ्गलधामा च नित्याग्निहोत्रवर्धनः। नित्यकर्मनियोक्ता च नित्यसत्त्वस्थितस्तथा। निम्बपादपमूलस्थ निरन्तराग्निरक्षिता। निःस्पृहो निर्विकल्पश्च निरङ्कुशगतागतिः। निश्चितकामनादोष निराशश्च निरञ्जनः। निर्विकल्पसमाधिस्थो निरपेक्षश्च निर्गुणः। निर्द्वन्द्वो नित्यसत्त्वस्थो निर्विकारश्च निश्चलः। निरालम्बो निराकारो निवृत्तगुणदोषकः। नोल्करविजयानन्दमहिषां गतिदायकः। नोल्करविजयानन्दमहिषां गतिदायकः। नरसिंहगणोदासदत्तप्रचारसाधनः। नैष्ठिकब्रह्मचर्यश्च नैष्कर्म्यः परिनिष्ठतः। पण्डरी पाण्डुरङ्गाख्यः पाटिल तात्याजी मातुलः। पतितपावनश्चासौ पत्रिग्रामसमुद्भवः। पदविसृष्टगङ्गाम्भः पदाम्बुजनतावनः। परब्रह्मस्वरूपी च परमकरुणालयः। परतत्त्वप्रदीपश्च परमार्थनिवेदकः। परमानन्दनिस्यन्दः परञ्ज्योतिः परात्परः। परमेष्ठी परं धाम परमेश्वर एव सः। परमः सद्गुरुश्चासौ परमाचार्य उच्यते। परधर्मभयात् भक्तान् स्वे स्वे धर्मे नियोजकः। परार्थैकान्तसम्भूतिः परमात्मा परागतिः। पापतापौघसंहारी पामरव्याजपण्डितः। पापाद्दासं समाकृष्य पुण्यमार्गप्रवर्तकः। पिपीलिकासुखान्नदः पिशाचेषु व्यवस्थितः। पुत्रकामेष्ठियागादे कृते सन्तानवर्धनः। पुनरुज्जीवितप्रेम पुनरावृत्तिनाशकः। पुनः पुनरिहागम्य भक्तेभ्यः सद्गतिप्रदः। पुण्डरीकायताक्षश्च पुण्यश्रवणकीर्तनः। पुरन्दरादिभक्ताग्र्य परित्राणधुरन्धरः। पुराणपुरुषश्चासौ पुरीशः पुरुषोत्तमः। पूजापराङ्मुखः पूर्णः पूर्णवैराग्यशोभितः। पूर्णानन्दस्वरूपी च तथा पूर्णकृपानिधिः। पूर्णचन्द्रः समाह्लादि पूर्णकामश्च पूर्वजः। प्रणतपालनोद्युक्तः प्रणतार्तिहरस्तथा। प्रत्यक्षदेवतामूर्तिः प्रत्यगात्मनिदर्शकः। प्रपन्नपारिजातश्च प्रपन्नानां परागतिः। प्रमाणातीतचिन्मूर्तिः प्रमादाभिधमृत्युजित्। प्रसन्नवदनश्चासौ प्रसादाभिमुखद्युतिः। प्रशस्तवाक्प्रशान्तात्मा प्रियसत्यमुदाहरन्। प्रेमदः प्रेमवस्यश्च प्रेममार्गैकसाधनः। बहुरूपनिगूढात्मा बलधृप्तदमक्षमः। बलातिदर्पभय्याजि महागर्वविभञ्जनः। बुधसन्तोषदश्चैव बुद्धः बुधजनावनः। बृहद्बन्धविमोक्ता च बृहद्भारवः क्षमः। ब्रह्मकुलसमुद्भूतः ब्रह्मचारिव्रतस्थितः। ब्रह्मानन्दामृते मग्नः ब्रह्मानन्दः स एव च। ब्रह्मानन्दलसदृष्टिः ब्रह्मवादी बृहच्छ्रवः। ब्राह्मणस्त्रीविसृष्टोल्का तज्जितस्वाकृतिस्तथा। ब्राह्मणानामसेदिस्थः ब्रह्मण्यो ब्रह्मवित्तमः। भक्तदासगणुप्राणमानवृत्त्यादिरक्षकः। भक्तात्यन्तहितैषी। भक्तहितैषी च भक्ताश्रितदयापरः। भक्तार्थे धृतदेहश्च भक्तार्थे दग्धहस्तकः। भक्तपरागतिश्चासौ भक्तवत्सल एव च। भक्तमानसवासी च भक्तातिसुलभस्तथा। भक्तभवाब्धिपोतश्च भगवान् भजतां सुहृत्। भक्तसर्वस्वहारी च भक्तानुग्रहकातरः। भक्तरास्म्यादि सर्वेषाम् अमोघाभयसम्प्रदः। भक्तावनसमर्थश्च भक्तावनधुरन्धरः। भक्तभावपराधीन भक्तात्यन्तहितौषधम्। भक्तावनप्रतिज्ञश्च भजतामिष्टकामधुक्। भक्तहृत्पद्मवासी च भक्तिमार्गप्रदर्शकः। भक्ताशयविहारी च भक्तसर्वमलापहः। भक्तबोधैकनिष्ठश्च भक्तानां सद्गतिप्रदः। भद्रमार्गप्रदर्शी च भद्रं भद्रमिति ब्रुवन्। भद्रश्रवश्च भन्नुमायि साध्वी महितशासनः। भयसन्त्रस्तकापत्ते मोघाभयवरप्रदः। भयहीनो भयत्राता भयकृद्भयनाशनः। भववारिधिपोतश्च भवलुण्ठनकोविदः। भस्मदाननिरस्ताधिव्याधिदुःखाशुभाकिलः। भस्मसात्कृतभक्तारी भस्मसात्कृतमन्मदः। भस्मपूतमसीधिस्थ भस्मदग्धाखिलामयः। भागोजिकुष्ठरोगज्ञः भाषाखिलसुवेदितः। भाष्यकृद्भावगम्यश्च भारसर्वपरिग्रहः। भागवतसहायश्च भावनाशून्यतः सुखी। भागवतप्रधानश्च तथा भागवतोत्तमः। भाटे द्वेषं समाकृष्य भक्तिं तस्मै प्रदत्तवान्। भिल्लरूपेण दत्तां भिक्षान्नदानशेषभुक्। भिक्षाधर्ममहाराजो भिक्षौघदत्तभोजनः। भीमाजिक्षयपापज्ञस्तथा भीमबलान्वितः। भीतानां भीतिनाशी च तथा भीषणभीषणः। भीषाचालितसूर्याग्निमघवन्मृत्युमारुतः। भुक्तिमुक्तिप्रदाता च भुजगात्रक्षितप्रजः। भुजङ्गरूपमाविश्य सहस्रजनपूजितः। भुक्त्वा भोजनदातॄणां दग्धप्रागुत्तराशुभः। भूटिद्वारा गृहं बद्ध्वा कृतसर्वमतालयः। भूभृत्समोपकारी च भूमासौ भूषयस्तथा। भूतशरण्यभूतश्च भूतात्मा भूतभावनः। भूतप्रेतपिशाचादीन् धर्ममार्गे नियोजयन्। भृत्यस्य भृत्यसेवाकृद्भृत्यभारवहस्तथा। भेकं दत्तवरं स्मृत्वा सर्पस्यादपि रक्षकः। भोगैः सर्वेष्वसक्तात्मा भैषज्येभिषजाम्बरः। मर्करूपेण भक्तस्य रक्षणे तेन ताडितः। मन्त्रघोषमसीदिस्थ मदाभिमानवज्जितः। मधुपानभृशाशक्तिं दिव्यशक्त्या व्यपोहकः। मसीध्यां तुलसीपूजामग्निहोत्रं च शासकः। महावाक्यसुधामज्ञ महाभागवतस्तथा। महानुभावतेजस्वी महायोगेश्वरश्च सः। महाभयपरित्राता महात्मा च महाबलः। माधवराय देशपाण्डे सख्युः साहाय्यकृत्तथा। मानापमानयोस्तुल्य मार्गबन्धुश्च मारुतिः। मायामानुषरूपेण गूढैश्वर्यपरात्परः। मार्गस्थदेव सत्कार कार्य इत्यनुशासित। मारीग्रस्थबोटीत्राता माचालोच्छिष्टभोजनः। मिरीकरं सर्पगण्डाद्दैवाज्ञाप्ताद्विमोचयन्। मितवाक्मितभुक्चैव मित्रे शत्रौ सदा समः। मीनाताये प्रसूत्यर्थं प्रेषिताय रथं ददत्। मुक्तसंहानं वादे मुक्तसंसृतिबन्धनः। मुहुर्देवावतारादि नामोच्चारणनिवृतः। मूर्तिपूजानुशास्ता च मूर्तिमानप्यमूर्तिमान्। मूले शास्त्री गुरोर्घोलप महाराजस्य रूपधृत्। मृतसूनुं समाकृष्य पूर्वमातरि योजयन्। मृदालयनिवासे च मृत्युभीतिव्यपोहकः। मेघश्यामाय पूजार्थं शिवलिङ्गमुपाहरन्। मोहकलिलतीर्णश्च मोहसंशयनाशकः। मोहिनीराजपूजायां कुलकर्ण्यप्पानियोजकः। मोक्षमार्गसहायश्च मौनव्याख्याप्रबोधकः। यज्ञदानतपोनिष्ठ यज्ञशिष्ठान्नभोजनः। यतीन्द्रियमनोबुद्धि यतिधर्मसुपालकः। यतो वाचो निवर्तन्ते तदानन्दसुनिष्ठितः। यत्नातिशयसेवाप्त गुरुपूर्णकृपाबलः। यथेच्छः सूक्ष्मसञ्चारी यथेष्टदानधर्मकृत्। यन्त्रारूढं जगत्सर्वं मायया भ्रामयत् प्रभुः। यमकिङ्करसन्त्रस्त सामन्तस्य सहायकृत्। यमदूतपरिक्लिष्टपुरन्दरसुरक्षकः। यमभेति विनाशी च यवनालयभूषणः। यसपापि महाराजः यशः पूरितभारतः। यक्षरक्षः पिशाचानां सान्निध्यादेव नाशकः। युक्तभोजननिद्रिश्च युगान्तरचरित्रवित्। योगशक्तिजितस्वप्नः योगमाया समावृतः। योगवीक्षणसन्दत्त परमानन्दमूर्तिमान्। योगिविध्यानगम्यश्च योगक्षेमवहस्तथा। रथस्य रजतास्वेषु कृतेष्वम्लानमानसः। रसश्च रससारज्ञः रसनारसजिच्च सः। रसोऽप्यस्य परं दृष्ट्वा निवर्तितमहाशयः। रक्षणात् पोषणात् सर्वपितृमातृगुरुप्रभुः। रागद्वेषवियुक्तात्मा राकाचन्द्रसमाननः। राजीवलोचनश्चैष राजभिश्चाभिवन्दितः। रामभक्तिप्रपूर्णश्च रामरूपप्रदर्शकः। रामसारूप्यलब्धश्च रामसायीति विश्रुतः। रामदूतमयश्चासौ राममन्त्रोपदेशकः। राममूर्त्यादिसङ्कर्ता रासने कुलवर्धनः। रुद्रतुल्यप्रकोपश्च रुद्रकोपदमक्षमः। रुद्रविष्णुकृताभेदः रूपिणी रूप्यमोहजित्। रूपे रूपे चिदात्मानां पश्यध्वमिति बोधकः। रूपाद्रूपान्तरं यातो मृत इत्यभयप्रदः। रेगे शिशो तथान्धंस्य सताङ्गतिविधायकः। रोगदारिद्र्यदुःखाहीन् भस्मदानेन वारयन्। रोदनाताद्रचित्तश्च रोमहर्षादवाकृतिः। लघ्वोऽसी लघुनिद्रश्च लब्धा स्वग्रामणिस्तुतः। लघुडोद्धृतरोहिल्लास्तम्भनात्तत्पनाशकः। ललिताद्भुतचारित्र लक्ष्मीनारायणस्तथा। लीलामानुषदेहस्थो लीलामानुषकर्मकृत्। लेले शास्त्रिश्रुतिप्रीत्या मसीदि वेदघोषणः। लोकाभिरामो लोकेशो लोलुपत्वविवर्जितः। लोकेषु विहरंश्चापि सच्चिदानन्दसंस्थितः। लोणिवाण्यगणोदासं महापायाद्विमोचकः। वस्त्रवत्वपुरुद्वीक्ष स्वेच्छत्यक्तकलेवरः। वस्त्रवद्देहमुत्सृज्य पुनर्देहं प्रविष्टवान्। वन्ध्यादोषविमुक्त्यर्थं तद्वस्त्रेणारिकेलदः। वासुदेवैकसन्तुष्टिः वादद्वेषमदाप्रियः। विद्याविनयसम्पन्नो विधेयात्मा च वीर्यवान्। विविक्तदेशसेवी च विश्वभावनभावितः। विश्वमङ्गलमाङ्गल्यो विषयात् संहृतेन्द्रियः। वीतरागभयक्रोधः क्रुद्धान्धीक्षणसम्प्रदः। वेदान्ताम्बुजसूर्यश्च वेदिस्थाग्निविवर्धनः। वैराग्यपूर्णचारित्र वैकुण्ठप्रियकर्मकृत्। वैहायसगतिश्चासौ व्यामोहप्रशमौषधम्। शत्रुच्छेदैकमन्त्रं स शरणागतवत्सलः। शरणागतभीमाजी स्वान्दभेकादिरक्षकः। शरीरस्था शरीरस्थः शरीरानेकसंहृतः। शश्वप्तराथ सर्वेह शरीरकर्म केवलः। शाश्वतधर्मगोप्ता च शान्तिदान्तिविभूषितः। शिरस्तम्भितगङ्गाम्भः शान्ताकारः स एव च। शिष्टधर्ममनुप्राप्य मौलानापादसेवितः। शिवदः शिवरूपश्च शिवशक्तियुतस्तथा। सिरीयानसुतोद्वाहं यथोक्तं परिपूरयन्। शीतोष्णसुखदुःखेषु समः शीतलवाक्सुतः। शिर्डिन्यस्य गुरोर्देहः शिर्डित्यक्तकलेवरः। शुक्लाम्बरधरश्चैव शुद्धसत्त्वगुणस्थितः। शुद्धज्ञानस्वरूपश्च शुभाशुभविवर्जितः। शुभ्रमार्गेण नेतानृन् तद्विष्णुः परमं पदम्। सेलुगुरुकुले वासी शेषसायी तथैव च। श्रीकण्ठः श्रीकरः श्रीमान् श्रेष्ठः श्रेयो विधायकः। श्रुतिस्मृतिशिरोरत्नविभूषितपदाम्बुजः। श्रेयान् स्वधर्म इत्युक्त्वा स्वे स्वे धर्मनियोजकः। सखा रामसशिष्यश्च सकलाश्रयकामधुक्। सगुणो निर्गुणश्चैव सच्चिदानन्दमूर्तिमान्। सज्जनमानसव्योमराजमानसुधाकरः। सत्कर्म। तपनिरतश्चासौ सत्सन्तानवरप्रदः। सत्यव्रतश्च सत्यं च सत्सुलभोऽन्यदुर्लभः। सत्यवाक् सत्यसङ्कल्पः सत्यधर्मपरायणः। सत्यपराक्रमश्चासौ सत्यद्रष्टा सनातनः। सत्यनारायणश्चासौ सत्यतत्त्वप्रबोधकः। सत्पुरुषः सदाचारः सदा परहिते रतः। सदा क्षिप्तनिजानन्दः सदानन्दश्च सद्गुरुः। सदा जनहितोद्युक्तः सदात्मा च सदाशिवः। सदात्र चित्तसद्रूपी सदाश्रय सदाजितः। सन्न्यासयोगयुक्तात्मा सन्मार्गस्थापनव्रतः। सबीजं फलमादाय निर्बीजं परिणामकः। समदुःखः सुखस्वस्थः समलोष्टास्मकाञ्चनः। समर्थसद्गुरुश्रेष्ठः समानरहितश्च सः। समाश्रितजनत्राणव्रतपालनतत्परः। समुद्रसमगाम्भीर्यः सङ्कल्परहितश्च सः। संसारतापहार्यङ्घ्रि तथा संसारवज्जितः। संसारोत्तारनामा च सरोजदलकोमलः। सर्पादिभयहारी च सर्परूपेऽप्यवस्थितः। सर्वकर्मफलत्यागी सर्वत्र समवस्थितः। सर्वतः पाणिपादश्च सर्वतोक्षिशिरोमुखः। सर्वतः श्रुतिमान्मूर्तिः सर्वमावृत्य संस्थितः। सर्वधर्मसमत्राता सर्वधर्मसुपूजितः। सर्वधर्मान् परित्यज्य गुर्वीशं शरणं गतः। सर्वधीसाक्षिभूतश्च सर्वनामाभिसूचितः। सर्वभूतान्तरात्मा च सर्वभूताशयस्थितः। सर्वभूतादिवासश्च सर्वभूतहिते रतः। सर्वभूतात्मभूतात्मा सर्वभूतसुहृच्च सः। सर्वभूतनिशोन्निद्रः सर्वभूतसमाधृतः। सर्वज्ञः सर्ववित् सर्वः सर्वमतसुसम्मतः। सर्वब्रह्ममयं द्रष्टा सर्वशक्त्युपबृंहितः। सर्वसङ्कल्पसन्न्यासी तथा सर्वसङ्गविवर्जितः। सर्वलोकशरण्यश्च सर्वलोकमहेश्वरः। सर्वेशः सर्वरूपी च सर्वशत्रुनिबर्हणः। सर्वैश्वर्यैकमन्त्रं च सर्वेप्सितफलप्रदः। सर्वोपकारकारी च सर्वोपास्यपदाम्बुजः। सहस्रशीर्षमूर्तिश्च सहस्राक्षः सहस्रपात्। सहस्रनाम सुश्लाघी सहस्रनामलक्षितः। साकारोऽपि निराकारः साकाराच्चासुमानितः। सायीति सज्जानैः प्रोक्तः सायी देवा स एव हि। सायी राम सायिनाथश्च सायीशः सायि सत्तमः। सालोक्य साक्षि सामीप्य सायुज्यपददायकः। साक्षात्कृतः हरिप्रीत्या सर्वशक्तियुतश्च सः। साक्षात्कारप्रदाता च साक्षात् मन्मथमर्दनः। सिद्धेशः सिद्धसङ्कल्पः सिद्धिदः सिद्धवाङ्मुखः। सुकृतः दुष्कृतातीतः सुखेषु विगतस्पृहः। सुखदुःखसमश्चैव सुधास्यन्दिमुखोज्ज्वलः। स्वेच्छामात्रजडद्देहः स्वेच्छोपाततनुस्तथा। स्वीकृतभक्तरोगश्च स्वे महिम्नि प्रतिष्ठितः। हरिसाठे तथा नानां कामादिः परिरक्षकः। हर्षामर्षभयोद्वेगैर्निर्मुक्तविमलाशयः। हिन्दुमुस्लिं समूहानां मैत्रीकरणतत्परः। ओङ्कारेणैव सुक्षिप्रं स्तब्धप्रचण्डमारुतः। हृदयग्रन्थिभेदे च हृदयग्रन्थिवर्जितः। शान्तानन्तदौर्जन्य क्षितिपालादिसेवितः। क्षिप्रप्रसाददाता च क्षेत्रे कृतस्वशिर्डिकः। इति श्री साई सहस्रनामस्तोत्रम्। श्री दत्तात्रेय सहस्रनामस्तोत्रम्। निखिलागमतत्त्वज्ञ ब्रह्मध्यानपरायण वदास्माकं मुख्युपायं सूत सर्वोपकारकम्। सर्वदेवेषु को देवः सद्यो मोक्षप्रदो भवेत्, को मनुर्वा भवेत्तस्य सद्य प्रीतिकरो ध्रुवम्। सूत उवाच निगमागमतत्त्वज्ञो ह्यवधूतश्चिदम्बरः। भक्तवात्सल्यप्रवणो दत्त एव हि केवलः। सदा प्रसन्नवदनो भक्तचिन्तैकतत्परः। तस्य नामान्यनन्तानि वर्तन्तेथाप्यतः परम्। दत्तस्य नाम साहस्रं तस्य प्रीतिविवर्धनम्। यस्त्विदं पठते नित्यं दत्तात्रेयैकमानसः। मुच्यते सर्वपापेभ्यः स सद्यो नात्र संशयः। अन्ते तद्धाम संयाति पुनरावृत्तिदुर्लभम्। अस्य श्रीमद्दत्तात्रेय सहस्रनाम स्तोत्रमन्त्रस्य अवधूत ऋषिः, अनुष्टुप् छन्दः, दिगम्बरो देवता, ॐ बीजं, ह्रीं शक्तिः, क्रौं कीलकम्। श्रीदत्तात्रेय प्रीत्यर्थे जपे विनियोगः। ध्यानम्। दिगम्बरं भस्मविलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तम्। स्तोत्रम्। दत्तात्रेयो महायोगे योगेशश्चामरप्रभुः। मुनिर्दिगम्बरो बालो मायामुक्तो मदापहः। अवधूतो महानाथः शङ्करो मरवल्लभः। महादेवश्चादिदेवः पुराणप्रभुरीश्वरः। सत्त्वकृत्सत्त्वभृद्भावः सत्त्वात्मा सत्त्वसागरः। सत्त्ववित् सत्त्वसाक्षी च सत्त्वसाध्यो मराधिपः। भूतकृद्भूतभृच्चैव भूतात्मा भूतसम्भवः। भूतभावो भवो भूतवित्तथा भूतकारणः। भूतसाक्षी प्रभूतिश्च भूतानां परमागतिः। भूतसङ्गविहीनात्मा भूतात्मा भूतशङ्करः। भूतनाथो महानाथ आदिनाथो महेश्वरः। सर्वभूतनिवासात्मा भूतसन्तापनाशनः। सर्वात्मा सर्वभृत् सर्वः सर्वज्ञः सर्वनिर्णयः। सर्वसाक्षी बृहद्भानुः सर्ववित् सर्वमङ्गलः। शान्तः सत्यः समः पूर्णो एकाकी कमलापतिः। रामो रामप्रियश्चैव विरामो रामकारणः। शुद्धात्मा पावनोऽनन्तप्रतीतः परमार्थभृत्। हंससाक्षी विभुश्चैव प्रभुः प्रलय इत्यपि। सिद्धात्मा परमात्मा च सिद्धानां परमागतिः। सिद्धिसिद्धस्तथा साध्यः साधनोऽप्युत्तमस्तथा। सुलक्षणः सुमेधावी विद्यावान् विगतान्तरः। विच्वरश्च महाबाहुर्बहुलानन्दवर्धनः। अव्यक्तपुरुषः प्राज्ञः परज्ञः परमार्थतृ। परापरविनिर्मुक्तो युक्तस्तत्त्वप्रकाशवान्। दयावान् भगवान् भावी भावात्मा भावकारणः। भवसन्तापनाशश्च पुष्पवान् पण्डितो बुधः। प्रत्यक्षवस्तुर्विश्वात्मा प्रत्यग्ब्रह्म सनातनः। प्रमाणविगतश्चैव प्रत्याहारनियोजकः। प्रणवः प्रणवातीतः प्रमुखः प्रलयात्मकः। मृत्युञ्जयो विविक्तात्मा शङ्करात्मा परो वपुः। परमस्तनुविज्ञेयः परमात्मनि संस्थितः। प्रबोधकलनाधारः प्रभावप्रवरोत्तमः। चिदम्बरश्चिद्विलासश्चिदाकाशश्चिदुत्तमः। चित्तचैतन्यचित्तात्मा देवानां परमागतिः। अचेत्यश्चेतनाधारश्चेतना चित्तविक्रमः। चित्तात्मा चेतनारूपो लसत्पङ्कजलोचनः। परं ब्रह्म परं ज्योतिः परं धाम परं तपः। परं सूत्रं परं तन्त्रं पवित्रः परमोहवान्। क्षेत्रज्ञ क्षेत्रगः क्षेत्र क्षेत्राधारः पुरञ्जनः। क्षेत्रशून्यो लोकसाक्षी क्षेत्रवान् बहुनायकः। योगेन्द्रो योगपूज्यश्च योग्य आत्मविदां शुचिः। योगमायाधरस्थानुरचलः कमलापतिः। योगेशो योगनिर्माता योगज्ञानप्रकाशनः। योगपालो लोकपालः संसारतमनाशनः। गुह्यो गुह्यतमो गुप्तो मुक्तो युक्तः सनातनः। गहनो गगनाकारो गम्भीरो गणनायकः। गोविन्दो गोपतिर्गोप्ता गोभागो भावसंस्थितः। गोसाक्षी गोतमारिश्च गान्धारो गगनाकृतिः। योगयुक्तो भोगयुक्तः शङ्कामुक्तसमाधिमान्। सहजः सकलेशानः कार्तवीर्यपरप्रदः। सरजो विरजो पुंसो पावनः पापनाशनः। परावरविनिर्मुक्तः परं ज्योतिः पुरातनः। नानाज्योतिरनेकात्मा स्वयं ज्योतिः सदाशिवः। दिव्यज्योतिर्मयश्चैव सत्यविज्ञानभास्करः। नित्यशुद्धः परः पूर्णः प्रकाशः प्रकटोद्भवः। प्रमादविगतश्चैव परेशः परविक्रमः। योगी योगो योगपश्च योगाभ्यासप्रकाशनः। योक्ता मोक्ता विधाता च त्राता पाता निरायुधः। नित्यमुक्तो नित्ययुक्तः सत्यः सत्यपराक्रमः। सत्त्वशुद्धिकरः सत्त्वस्तथा सत्त्वभृतां गतिः। श्रीधरः श्रीवपुः श्रीमान् श्रीनिवासो मराचितः। श्रीनिधिः श्रीपतिश्रेष्ठः श्रेयस्कश्चरमाश्रयः। त्यागी त्यागार्थसम्पन्नस्त्यागात्मा त्यागविग्रहः। त्यागलक्षणसिद्धात्मा त्यागज्ञस्त्यागकारणः। भोगो भोक्ता तथा भोग्यो भोगसाधनकारणः। भोगी भोगार्थसम्पन्नो भोगज्ञानप्रकाशनः। केवलः केवसः कृष्णः कम्बासः कमलालयः। कमलासनपूज्यश्च हरिरज्ञानखण्डनः। महात्मा महदादिश्च महेशोत्तमवन्दितः। मनोबुद्धिविहीनात्मा मानात्मा मानवाधिपः। भुवनेशो विभूतिश्च धृतिर्मेधा स्मृतिर्धया। दुःखदावानलो बुद्धः प्रबुद्धः परमेश्वरः। कामः क्रोधः चैव दम्भदर्पमदापहः। अज्ञानतिमिरारिश्च भवारिर्भुवनेश्वरः। रूपकृद्रूपभृद्रूपी रूपात्मा रूपकारणः। रूपज्ञो रूपसाक्षी च नामरूपो गुणान्तकः। अप्रमेयप्रमेयश्च प्रमाणं प्रणवाश्रयः। प्रमाणरहितो चिन्त्यश्चेतना विगतो जरः। अक्षरोक्षरमुक्तश्च विज्वरो ज्वरनाशनः। विशिष्टो वित्तशास्त्री च दृष्टो दृष्टान्तवर्जितः। गुणेशो गुणकायश्च गुणात्मा गुणभावनः। अनन्तगुणसम्पन्नो गुणगर्भो गुणाधिपः। गणेशो गुणनाथश्च गुणात्मा गणभावनः। गणबन्धुर्विवेकात्मा गुणयुक्तः पराक्रमी। अन्तज्ञक्रतुरिज्ञश्च कृतज्ञः सफलाश्रयः। यज्ञश्च यज्ञफलदो यज्ञयुज्योमरोत्तमः। हिरण्यगर्भः श्रीगर्भः खगर्भः कुणपेश्वरः। मायागर्भो लोकगर्भः स्वयंभूर्भुवनान्तकः। निष्पापो निबिडो नन्दी बोधि बोधसमाश्रयः। बोधात्मा बोधनात्मा च भेदवैतण्डखण्डनः। स्वाभाव्यो भावनिर्मुक्तो व्यक्तो व्यक्तसमाश्रयः। नित्यतृप्तो निराभासो निर्वाणः शरणः सुहृत्। गुह्येशो गुणगम्भीरो गुणदोषनिवारणः। गुणसङ्गविहीनश्च योगारेतर्पनाशनः। आनन्दः परमानन्दः स्वानन्दसुखवर्धनः। सत्यानन्दश्चिदानन्दः सर्वानन्दपरायणः। सद्रूपः सहजः सत्यः स्वानन्दः सुमनोहरः। सर्वः सर्वान्तरश्चैव पूर्वात् पूर्वतरस्तथा। खमयः खपरः खादिः खं ब्रह्म खतनुः खगः। खवासाः खविहीनश्च खनिधिः खपराश्रयः। अनन्तश्चादिरूपश्च सूर्यमण्डलमध्यगः। आमोघः परमामोघः परोक्षः परदः कविः। विश्वचक्षुर्विश्वसाक्षी विश्वबाहुर्धनेश्वरः। धनञ्जयो महातेजास्तेजिष्ठस्तैजसः सुखी। ज्योतिर्ज्योतिर्मयो जेता ज्योतिषां ज्योतिरात्मकः। ज्योतिषामपि ज्योतिश्च जनको जनमोहनः। जितेन्द्रियो जितक्रोधो जितात्मा जितमानसः। जितसङ्गो जितप्राणो जितसंसारवासनः। निर्वासनो निरालम्बो निर्योगक्षेमवज्जितः। निराहो निरहंकारो निरासी निरुपाधिकः। नित्यबोधो विविक्तात्मा विशुद्धोत्तमगौरवः। विद्यार्थी परमार्थी च श्रद्धार्थी साधनात्मकः। प्रत्याहारी निराहारी सर्वाहारपरायणः। नित्यशुद्धो निराकाङ्क्षी पारायणपरायणः। अणुरणुतरः सूक्ष्मस्थूलस्थूलतरस्तथा। एकस्तथानेकरूपो विश्वरूपः सनातनः। नैकरूपो विरूपात्मा नैकबोधमयस्तथा। नैकनाममयश्चैव नैकविद्याविवर्धनः। एकश्चैकान्तिकश्चैव नानाभावविवर्जितः। एकाक्षरस्तथा बीजः पूर्णबिम्बः सनातनः। मन्त्रवीर्यो मन्त्रबीजः शास्त्रवीर्यो जगत्पतिः। नानावीर्यधरश्चैव सक्रेशः पृथिवीपतिः। प्राणेशः प्राणदः प्राणः प्राणायामपरायणः। प्राणपञ्चकनिर्मुक्तः कोशपञ्चकवर्जितः। निश्चलो निष्कलो सङ्गो निष्प्रपञ्चो निरामयः। निराधारो निराकारो निर्विकारो निरञ्जनः। निष्प्रतीतो निराभासो निरासक्तो निराकुलः। निष्ठा सर्वगतश्चैव निरारम्भो निराश्रयः। निरन्तरः सर्वगुप्ता शान्तो दान्तो महामुनिः। निःशब्दः सुकृतः स्वस्थः सत्यवादी सुरेश्वरः। ज्ञानदो ज्ञानविज्ञानी ज्ञानात्मानन्दपूरितः। ज्ञानयज्ञविदां दक्षो ज्ञानाग्निज्वलनो बुधः। दयावान् भवरोगारिश्चिकित्साचरमागतिः। चन्द्रमण्डलमध्यस्थश्चन्द्रकोटिसुशीतलः। यन्त्रकृत्परमो यन्त्री यन्त्रारूढा पराजितः। यन्त्रविद्यन्त्रवासश्च यन्त्राधारो धराधरः। तत्त्वज्ञस्तत्त्वभूतात्मा महत्तत्त्वप्रकाशनः। तत्त्वसङ्ख्यानयोगज्ञः साङ्ख्यः शास्त्रप्रवर्तकः। अनन्तविक्रमो देवो माधवश्च धनेश्वरः। साधुः साधुवरिष्ठात्मा सावधानो मरुत्तमः। निःसङ्कल्पो निराधारो दुर्धरो ह्यात्मवित्पतिः। आरोग्यसुखदश्चैव प्रवरो वासवस्तथा। परेशः परमोदारः प्रत्यक्षैतन्यदुर्गमः। दुराधर्षो दुरावासो दूरत्वपरिनाशनः। वेदविद्वेदकृद्वेदो वेदात्मा विमलाशयः। विवक्तसेवी च संसारश्रमनाशनस्तथा। ब्रह्मयोनिबृहद्योनिर्विश्वयोनिर्विदेहवान्। विशालाक्षो विश्वनाथो हाटकाङ्गदभूषणः। अबाध्यो जगदाराध्यो जगदाचवपालनः। जनवान् धनवान् धर्मी धर्मगो धर्मवर्धनः। अमृतः शाश्वतः साध्यः सिद्धिदः सुमनोहरः। खुलु ब्रह्म खुलु स्थानो मुनीनां परमागतिः। उपद्रष्टा तथा श्रेष्ठः शुचिभूतो ह्यनामयः। वेदसिद्धान्तवेद्यश्च मानसाह्लादवर्धनः। देहादन्यो गुणादन्यो लोकादन्यो विवेकवित्। तुष्टस्वप्नहरश्चैव गुरुर्गुरुवरोत्तमः। कर्मे कर्मविनिर्मुक्तः सन्न्यासी साधकेश्वरः। सर्वभावविहीनश्च तृष्णासङ्गनिवारकः। त्यागी त्यागवपुस्त्यागस्त्यागदानविवर्जितः। त्यागकारणत्यागात्मा सद्गुरुः सुखदायकः। दक्षो दक्षादिवन्द्यश्च ज्ञानवादप्रवर्तकः। शब्दब्रह्ममयात्मा च शब्दब्रह्मप्रकाशवान्। ग्रसिष्णुः प्रभविष्णुश्च सहिष्णुर्विगतान्तरः। विद्वत्तमो महावन्द्यो विशालोत्तमवाङ्मुनिः। ब्रह्मविद्ब्रह्मभावश्च ब्रह्मर्षिब्राह्मणप्रियः। ब्रह्म ब्रह्मप्रकाशात्मा ब्रह्मविद्याप्रकाशनः। अत्रिवंशप्रभूतात्मा तापसोत्तमवन्दितः। आत्मवासी विधेयात्मा ह्यत्रिवंशविवर्धनः। प्रवर्तनो निवृत्तात्मा प्रलयोदकसन्निभः। नारायणो महागर्भो भार्गवप्रियकृत्तमः। सङ्कल्पदुःखदलन संसारतमनाशनः। त्रिविक्रमस्थिताकारस्त्रिमूर्तिस्त्रिगुणात्मकः। भेदत्रयहरश्चैव तापत्रयनिवारकः। दोषत्रयविभेदी च संशयार्णवखण्डनः। असंशयस्वसम्मूढो ह्यवादी राजवन्दितः। राजयोगी महायोगी स्वभावगलितस्तथा। पुण्यश्लोकः पवित्राङ्घ्रिध्यानयोगपरायणः। ध्यानस्थो ध्यानगम्यश्च विधेयात्मा पुरातनः। अविज्ञेयो ह्यन्तरात्मा मुख्यबिम्बसनातनः। जीवसञ्जीवनो जीवश्चिद्विलासश्चिदाश्रयः। महेन्द्रो मरमान्यश्च योगेन्द्रो योगवित्तमः। योगधर्मस्तथा योगस्तत्त्वस्तत्त्वविनिश्चयः। नैकबाहुरनन्तात्मा नैकनामपराक्रमः। नैकाक्षी नैकपादश्च नाथनाथोत्तमोत्तमः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्ररूपधृक्चैव सहस्रारमयोद्धवः। त्रिपादपुरुषश्चैव त्रिपादोध्वस्तथैव च। त्र्यम्बकश्च महावीर्यो योगवीर्यविशारदः। विजयी विनयी जेता वीतरागी विराजितः। रुद्रो रौद्रो महाभीमः प्राज्ञमुख्यः सदा शुचिः। अन्तज्योतिरनन्तात्मा प्रत्यगात्मा निरन्तरः। अरूपश्चात्मरूपश्च सर्वभावविनिवृतः। अन्तःशून्यो बहिःशून्यः शून्यात्मा शून्यभावनः। अन्तःपूर्णो बहिः पूर्णः पूर्णात्मा पूर्णभावनः। अन्तस्त्यागी बहिस्त्यागी त्यागात्मा सर्वयोगवान्। अन्तर्योगी बहिर्योगी सर्वयोगपरायणः। अन्तर्भोगी बहिर्भोगी सर्वभोगविदुत्तमः। अन्तर्निष्ठो बहिर्निष्ठः सर्वनिष्ठामयस्तथा। बाह्यान्तरविमुक्तश्च बाह्यान्तरविवर्जितः। शान्तः शुद्धो विशुद्धश्च निर्वाणः प्रकृते परः। अकालः कालनेमी च कालकालो जनेश्वरः। कालात्मा कालकर्ता च कालज्ञः कालनाशनः। कैवल्यपददाता च कैवल्यसुखदायकः। कैवल्यकलनाधारो निर्भरो हर्षवर्धनः। हृदयस्थो हृषीकेशो गोविन्दो गर्भवर्जितः। सकलागमपूज्यश्च निगमो निगमाश्रयः। पराशक्तिः पराकीर्तिः परावृत्तिर्निधिस्मृतिः। परविद्या पराक्षान्तिर्विभक्तिर्युक्तसद्गतिः। स्वप्रकाशः प्रकाशात्मा परसंवेदनात्मकः। स्वसेव्यस्वविदां स्वात्मा स्वसंवेद्यो नघक्षमी। स्वानुसन्धानशीलात्मा स्वानुसन्धानगोचरः। स्वानुसन्धानशून्यात्मा स्वानुसन्धानकाश्रयः। स्वबोधदर्पणो भङ्गः कन्दर्पकुलनाशनः। ब्रह्मचारी ब्रह्मवेत्ता ब्राह्मणो ब्रह्मवित्तमः। तत्त्वबोधः सुधावर्षः पावनः पापपावकः। ब्रह्मसूत्रविधेयात्मा ब्रह्मसूत्रार्थनिर्णयः। आत्यन्तिको महाकल्पः सङ्कल्पावर्तनाशनः। आधिव्याधिः हरश्चैव संशयार्णवशोषकः। तत्त्वात्मज्ञानसन्देशो महानुभवभावितः। आत्मानुभवसम्पन्नः स्वानुभावसुखाश्रयः। अचिन्त्यश्च बृहद्भानुप्रमदोत्कर्षनाशनः। अनिकेतप्रसन्तात्मा शून्यावासो जगद्वपुः। चिद्गतिश्चिन्मयश्चक्री मायाचक्रप्रवर्तकः। स्वर्णवर्णविदारम्भे सर्वारम्भपरायणः। पुराणप्रवरो दाता सुन्दरः कनकाङ्गदी। अनसूयात्मजो दत्तः सर्वज्ञः सर्वकामदः। कामजित्कामपालश्च कामी कामप्रदागमः। कामवान् कामपोषश्च सर्वकामनिवर्तकः। सर्वकर्मफलोत्पत्तिः सर्वकालफलप्रदः। सर्वकर्मफलैः सर्वकर्मफलाश्रयः। विश्वकर्मा कृतात्मा च कृतज्ञः सर्वसाक्षिकः। सर्वारम्भपरित्यागी जडोन्मत्तपिशाचवान्। भिक्षुर्भैक्षाकरश्चैव भैक्षाहारी निराश्रमी। अकूलश्चानुकूलश्च विकलो ह्यकलस्तथा। जटिलो वनचारी च दण्डी मुण्डी च गण्डवान्। देहधर्मविहीनात्मा ह्येकाकी सङ्गवर्जितः। आश्रम्यनाश्रमारम्भो नाचारी कर्मवर्जितः। असंदेही च संदेही न किञ्चिन्न च किञ्चनः। हृदेही देहशून्यश्च नाभावी भावनिर्गतः। न ब्रह्मा च परब्रह्म स्वयमेव निराकुलः। अनघश्चागुरुश्चैव नाथनाथोत्तमो गुरुः। द्विभुजः प्राकृतश्चैव जनकश्च पितामहः। अनात्मा न च नानात्मा नीतिर्नीतिमतां वरः। सहजः शत्रुससिद्धिश्चैकश्चिन्मात्र एव च। न कर्तापि च कर्ता च भोक्ता भोगविवर्जितः। तुरीयस्तुरीयातीतस्वच्छः सर्वमयस्तथा। सर्वाधिष्ठानरूपश्च सर्वध्येयविवर्जितः। सर्वलोकनिवासात्मा सकलोत्तमवन्दितः। देहभृद्देहकृच्चैव देहात्मा देहभावनः। देही देहविभक्तश्च देहभावप्रकाशनः। लयस्थो लयविच्चैव लयाभावश्च बोधवान्। लयातीतो लयस्यान्तो लयभावनिवारणः। विमुखप्रमुखश्चैव प्रत्यङ्मुखवदाचरी। विश्वभुक् विश्वधृक् विश्वो विश्वक्षेमकरस्तथा। अविक्षिप्तो प्रमादे च परद्धिः परमार्थतृक्। स्वानुभावविहीनश्च स्वानुभावप्रकाशनः। निरिन्द्रियश्च निर्बुद्धिर्निराभासो निराकृतः। निरहङ्काररूपात्मा निर्वपुः सकलाश्रयः। शोकदुःखहरश्चैव भोगमोक्षफलप्रदः। सुप्रसन्नस्तथा सूक्ष्मशब्दब्रह्मार्थसङ्ग्रहः। आगमापायशून्यश्च स्थानदश्च सदाङ्गतिः। अकृतः सुकृतश्चैव कृतकर्मा विनिवृतः। भेदत्रयहरश्चैव देहत्रयविनिर्गतः। सर्वकाममयश्चैव सर्वकामनिवर्तकः। सिद्धेश्वरो जरः पञ्चबाणदर्पहुताशनः। चतुरक्षरबीजात्मा स्वभूश्चित्कीर्तिभूषणः। अगाधबुद्धिरक्षुब्धश्चन्द्रसूर्याग्निलोचनः। यमदंष्ट्रोति संहर्ता परमानन्दसागरः। लीला विश्वम्भरो भानुर्भैरवो भीमलोचनः। ब्रह्मचर्माम्बरः कालस्त्वचलश्चलनान्तकः। आदिदेवो जगद्योनिर्वासवारिविमर्दनः। विकर्म कर्म कर्मज्ञो अनन्यगमको गमः। अबद्धकर्मशून्यश्च कामरागकुलक्षयः। योगान्धकारमथनः पद्मजन्मादिवन्दितः। भक्तकामोऽग्रजश्चक्री भावनिर्भावभावकः। भेदान्तको महानग्र्यो निगूहो गोचरान्तकः। कालाग्निशमनः शङ्खचक्रपद्मगदाधरः। दीप्तो दीनपतिः शास्ता स्वच्छन्दो मुक्तिदायकः। व्योमधर्माम्बरो भेत्ता भस्मधारी धराधरः। धर्मगुप्तोऽन्वयात्मा च व्यतिरेकार्थनिर्णयः। एकानेकगुणाभासा भासनिर्भासवज्जितः। भावाभावस्वभावात्मा भावाभावविभाववित्। योगि हृदयविश्रामोऽनन्तविद्याविवर्धनः। विज्ञान्तः कस्त्रिकालज्ञस्तत्त्वात्मा ज्ञानसागरः। इतीदं दत्तसाहस्रं सायं प्रातः पठेत्तु यः। स इहामुत्र लभते निर्वाणं परमं सुखम्। गुरुवारे दत्तभक्तो भक्तिभावसमन्वितः। पठेत् सदैव यो ह्येतत् स लभेत् चिन्तितं ध्रुवम्। इति श्रीमद्दत्तात्रेयपुराणे श्रीदत्तात्रेयसहस्रनाम।